पद्मावती पाहि अलमेल मंगा पद्मनाभ प्रिया अलमेल मंगा पद्मोद्भवा पाहि अलमेल मंगा पद्मालया पाहि अलमेल मंगा पाहि हरि प्रिये अलमेल मंगा पाहि मां पाहि अलमेल मंगा वर्णं जदद्भुजं प्रसन्नवदनं जाये सर्वविघ्नोपशान्तये यशस्थिरतवक्तार्याः पारेज्यव्रजतं विघ्नं निघ्नं दत्तं विश्वक्षेणं तमाश्रये। ओं श्री गोविंद गोविंद महाविष्णुस्य प्रवर्तमानः आर्तिब्राह्मणः सेतवराकले वैवस्वनन्द्रे कलिगे प्रथमभागे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे आग्नेयप्रदेशे कृष्णाकावेर्यो मध्यदेशे समस्त देवता ब्राह्मण हरिहरसन्निधौ अस्मिन् व्यवहारिका प्रभुवादि षष्ठी संवत्सराणां मध्ये क्रोधनाम संवत्सरे दक्षिणायणे शरदृतौ कार्तीक मासे शुक्लपक्षे एकादश्यां उत्तराभाद्रा नक्षत्रयुक्तायां रम्यवासरायुक्तायां राजाराष्ट्र अभिवर्धड्डं लोकक्षेमाभिवर्धड्डं अस्य यजमानस्य मे पेरु गोत्रं मनसुलो अनुकोंडि सर गोत्रस्य नामधेयस्य पत्नी समेतस्य पुत्रस्य सपुत्रकस्य सबान्धकस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवर्धड्डं सकलकार्य अनुकूल सिद्धर्थं श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्य मुखेन अद्य करिष्ये। गोविंद लक्ष्मी रमण गोविंद गोविंद।
स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान्थमर्धयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यागं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 प्रजापतिरकामयताश्वमेधेन यजेयेति सतपोतप्यत तस्य ते पाणस्य सप्तात्मनो देवता उदक्रामन् सा दीक्षाभवत् स एतानि वैश्वदेवान्यपश्यत् तान्यजुहोत् तैर्वै स दीक्षामवारुन्ध यद्वै ईश्वदेवानि जुहोति दीक्षामेव तैर्यजमानो वरुन्धे सप्तजुहोति सप्तहिता देवता उदक्रामन् अन्वहं जुहोति अन्वहमेव दीक्षामवरुन्धे त्रीणि वैश्वदेवानि जुहोति चत्वार्यौ उद्ग्रहणानि सप्त सम्पद्यन्ते सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे एकविंशतिं वैश्वदेवानि जुहोति एकविंशतिर्वै देवलोकाः द्वादशमासाः पञ्चर्तवः त्रय इमे लोकाः असावादित्य एकविंशः एष सुवर्गो लोकः तद्दैव्यं क्षत्रं सा श्रीः तद्ब्रह्मस्य विष्टपं तत्स्वराज्यमुच्यते त्रिगुंशतमौद्ग्रहणानि जुहोति
त्रिपुंशदक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे देहादिभज्य देवता अञ्जुहोति त्रियावृतो वै देवाः त्रियावृत इमे लोकाः येषान् लोकानामाप्यै येषान् लोकानां क्लृप्त्यै अपवा एतस्मात् प्राणाः क्रामन्ति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवेशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सत्त्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति प्रजापतिरश्वमेधमसृजत तगं सृष्टन्न किञ्चनोदयच्छत् तं वै ईश्वदेवान्येवोदयच्छन् यद्वै ईश्वदेवानि जुहोति यज्ञस्योद्यत्यै स्वाहाधिमाधीताय स्वाहा स्वाहाधीतं मनसे स्वाहा स्वाहा मनः प्रजापतये स्वाहा काय स्वाहा कस्मै स्वाहा कतमस्मै स्वाहेति प्राजापत्ये मुख्ये भवतः प्रजापतिमुखाभिरेवैनं देवताभिरुद्यच्छते अदित्यै स्वाहादित्यै मह्यै स्वाहादित्यै समृडीकायै स्वाहेत्याह इयं वा अदितिः अस्या एवैनं प्रतिष्ठायोद्यच्छते सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहेत्याह वाग्वै सरस्वती वाचैवैनमुद्यच्छते पूष्णे स्वाहा पूष्णे प्रपथ्याय स्वाहा पूष्णे नरन्धिषाय स्वाहेत्याह पशवो वै पूषा पशुभिरेवैनमुद्यच्छते त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहेत्याह त्वष्टा वै पशूनां मिथुनानागं रूपकृत् रूपमेव पशुषु दधाति अथो रूपैरेवैनमुद्यच्छते विष्णवे स्वाहा विष्णवे निखुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहेत्याह यज्ञो वै विष्णुः यज्ञायैवैनमुद्यच्छते पूर्णाहुतिमुत्तमाञ्जुहोति प्रत्युत्तभ्यै स यत्त्वाय सावित्रमष्टाकपालं प्रातर्निर्वपति अष्टाक्षरा गायत्री गायत्रं प्रातः सवनादेवैनं गायत्र्याश्छन्दसोऽधिनिर्मिमीते अथो प्रातः सवनमेव तेना आप्नोति गायत्रीं छन्दः सवित्रे प्रसवित्र एकादशकपालं मध्यन्दिने एकादशाक्षरा त्रिष्टुप् त्रैष्टुभं माध्यन्दिनगं सवनं माध्यन्दिना देवैनगं सवनात् त्रिष्टुभश्छन्दसोऽधिनिर्मिमीते अथो माध्यन्दिनमेव सवनन्तेना आप्नोति त्रिष्टुभं छन्दः सवित्र आसवित्रे द्वादशकपालमपराह्णे द्वादशाक्षरा जगति जागतं तृतीयसवनादेवैनं जगत्याश्छन्दसोऽधिनिर्मिमीते अथो तृतीयसवनमेव तेन आप्नोति जगतीं छन्दः ईश्वरो वा अश्वः प्रमुक्तः पराम्परावतङ्गन्तो इह धृतिस्वाहेह विधृतिस्वाहेह रन्तिस्वाहेह रमतिस्वाहेति चतस्र आहुतिर्जुहोति चतस्रो दिशः दिग्भिरेवैनं परिगृह्णाति आश्वत्थो व्रजो भवति प्रजापतिर्देवेभ्यो निलायत अश्वरूपं कृत्वा सोऽश्वत्थे संवत्सरमतिष्ठत् तदश्वत्थस्याश्वत्थत्वं यदाश्वत्थो व्रजो भवति स एवैनं योनौ प्रतिष्ठापयति आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामित्याह ब्राह्मण एव ब्रह्मवर्चसं दधाति तस्मात् पुरा ब्राह्मणो ब्रह्मवर्चस्य जायत अस्मिन् राष्ट्रे राजन्य इषव्यः शूरो महारथो जायतामित्याह राजन्य एव शौर्यं महिमानं दधाति तस्मात् पुरा राजन्य इषव्यः शूरो महारथो जायत दोग्ध्रीधेनुरित्याह धेन्वामेव पयो दधाति
तस्मात् पुरादोग्धैधेनुरजायत वोढा नड्वानित्याह वीर्यं दधाति तस्मात् पुरा वोढा नड्वा न जायत आशुः सप्तिरित्याह अश्व एव जवं दधाति तस्मात् पुराशुरश्वो जायत पुरन्धिर्योषेत्याह योषित्येव रूपं दधाति तस्मात् स्त्रीयुवतिः प्रिया भावुका जिष्णुरथेष्ठा इत्याह आह वै तत्र जिष्णुरथेष्ठा जायते यत्रैतेन यज्ञेन यजन्ते सभेयो युवेत्याह यो वै पूर्ववयसि स सभेयो युवा तस्माद्युवा पुमान् प्रियो भावुकः आस्य यजमानस्य वीरो जायतामित्याह आह वै तत्र यजमानस्य वीरो जायते यत्रैतेन यज्ञेन यजन्ते निकामे निकामे नः पर्जन्यो वर्षत्वित्याह निकामे निकामे ह वै तत्र पर्जन्यो वर्षति यत्रैतेन यज्ञेन यजन्ते फलिन्यो न ओषधयः पच्यन्तामित्याह फलिन्यो ह वै तत्र औषधयः पच्यन्ते यत्रैतेन यज्ञेन यजन्ते योगक्षेमो नः कल्पतामित्याह कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते प्रजापतिर्देवेभ्यो यज्ञान् व्यादिशत् स आत्मन्नश्वमेधमधत्त तन्देवा अब्रुवन् एष वावयज्ञः यदश्वमेधः अप्येवनोत्रास्विति तेभ्य एतानन्न होमान् प्रायच्छत् तानजुहोत् तैर्वै स देवानप्रीणात् यदन्न होमान् जुहोति देवानेव तैर्यजमानः प्रीणाति आज्येन जुहोति अग्नेर्वा एतद्रूपं यदाज्येन जुहोति अग्निमेव तत्प्रीणाति मधुना जुहोति महत्यैवा एतद्देवतायै रूपं यन्मधुना जुहोति महतीमेव तद्देवतां प्रीणाति तण्डुलैर्जुहोति पशूनां वा एतद्रूपं यत्तण्डुलैर्जुहोति पशूनेव तत्प्रीणाति पृथुकैर्जुहोति रुद्राणां वा एतद्रूपं यत्पृथुकैर्जुहोति रुद्रानेव तत्प्रीणाति लाजैर्जुहोति आदित्यानां वा एतद्रूपं यल्लाजैर्जुहोति आदित्यानेव तत्प्रीणाति करम्बैर्जुहोति विश्वेषां वा एतद्देवानागं रूपं यत्करम्बैर्जुहोति विश्वानेव तद्देवान् प्रीणाति धानाभिर्जुहोति नक्षत्राणां वा एतद्रूपं यद्धानाभिर्जुहोति नक्षत्राण्येव तत्प्रीणाति सक्तुभिर्जुहोति प्रजापतेर्वा एतद्रूपं यत्सक्तुभिर्जुहोति प्रजापतिमेव तत्प्रीणाति मसूस्यैर्जुहोति सर्वासां वा एतद्देवतानागं रूपं यन्मसूस्यैर्जुहोति सर्वा एव तद्देवता प्रीणाति प्रियङ्गुतण्डुलैर्जुहोति प्रियांगा हवैनामैते एतैर्वै देवा अश्वस्याङ्गानि समदधुः यत्प्रियङ्गुतण्डुलैर्जुहोति अश्वस्यैवाङ्गानि सन्दधाति दशाण्डानि जुहोति दशाक्षरा विराट् कृत्स्नस्यान्नाद्यस्यावरुध्यै प्रजापतिरश्वेधमसृजत तगं सृष्टगं रक्षागस्य जिघागं सन् एतान् प्रजापतिर्नक्तगं होमानपश्यत् तानजुहोत् तैर्वै स यज्ञाद्रक्षागस्य पाहन् यन्नक्तगं होमान् जुहोति यज्ञादेवतैर्यजमानो रक्षागस्य पहन्ति आज्येन जुहोति वज्रो वा आज्यं वज्रेणैव यज्ञाद्रक्षागस्य पहन्ति आज्यस्य प्रतिपदं करोति प्राणो वा आज्यं मुखत एवास्य प्राणं दधाति अन्नहोमान् जुहोति शरीरवदेवावरुन्धे व्यत्यासं जुहोति उभयस्यावरुध्यै
नक्तं जुहोति रक्षसामपहत्यै आज्येनान्ततो जुहोति प्राणो वा आज्यम् उभयत एवास्य प्राणं दधाति पुरस्ताच्चोपरिष्टाच्च एकस्मै स्वाहेत्याह अस्मिन्नेव लोके प्रतिष्ठति द्वाभ्यागस्वाहेत्याह अमुष्मिन्नेव लोके प्रतिष्ठति उभयोरेव लोकयोः प्रतिष्ठति मुष्मिग्गिष्ट शताय स्वाहेत्याह शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे सहस्राय स्वाहेत्याह आयुर्वै सहस्रम् आयुरेवावरुन्धे सत्त्वस्मै स्वाहेत्याह अपरिमितमेवावरुन्धे प्रजापतिं वा एष ईप्सतीत्याहुः यो ओश्वमेधेन यजत इति अथो आहुः सर्वाणि भूतानीति एकस्मै स्वाहेत्याह प्रजापतिर्वा एकः तमेवाप्नोति एकस्मै स्वाहा द्वाभ्यागस्वाहेत्यभिपूर्वमाहुतिर्जुहोति अभिपूर्वमेव सुवर्गं लोकमेति एकोत्तरं जुहोति एकवदेव सुवर्गं लोकमेति सन्ततं जुहोति स्वर्गस्य लोकस्य सन्तत्यै शताय स्वाहेत्याह शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे सहस्राय स्वाहेत्याह आयुर्वै सहस्रम् आयुरेवावरुन्धे अयुताय स्वाहा नियुताय स्वाहा प्रयुताय स्वाहेत्याह त्रय इमे लोकाः इमानेव लोकानवरुन्धे अर्बुदाय स्वाहेत्याह वाग्वा अर्बुदं वाचमेवावरुन्धे न्यर्बुदाय स्वाहेत्याह यो वै वाचो भूमा तन्यर्बुदं वाच एव भूमानमवरुन्धे समुद्राय स्वाहेत्याह समुद्रमेवाप्नोति मध्याय स्वाहेत्याह मध्यमेवाप्नोति अन्ताय स्वाहेत्याह अन्तमेवाप्नोति परार्धाय स्वाहेत्याह परार्धमेवाप्नोति उषसे स्वाहा व्युष्ट्यै स्वाहेत्याह रात्रिर्वा उषाः अहर्व्युष्टिः अहोरात्रे एवावरुन्धे अथो अहोरात्रयोरेव प्रतितिष्ठति तायदुभयैर्दिवा वा नक्तं वा जुहुयात् अहोरात्रे मोहयेत् उषसे स्वाहा युष्ट्यै स्वाहोदेश्यते स्वाहोद्यते स्वाहेत्यनुदिते जुहोति उदिताय स्वाहा सुवर्गाय स्वाहा लोकाय स्वाहेत्युदिते जुहोति अहोरात्रयोरव्यतिमोहाय भूत्मात्रा प्रभुः पित्रेत्यश्वनामानि जुहोति भयो देवैनं लोकयोर्नामधेयं गमयति आयनाय स्वाहा प्रायनाय स्वाहेत्युत्त्रावान् जुहोति सत्त्वमेवैनमस्कन्नगं सुवर्गं लोकं गमयति अग्नये स्वाहा सोमाय स्वाहेति पूर्वहोमान् जुहोति पूर्व एव द्विषन्तं भ्रातृव्यमतिक्रामति पृथिव्यै स्वाहा यजुरेवैतत् अग्नये स्वाहा सोमाय स्वाहेति पूर्वदीक्षा जुहोति पूर्व एव द्विषन्तं भ्रातृव्यमतिक्रामति पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहेत्येकविगुंसिनीं दीक्षां जुहोति एकविगुंशतिर्वै देवलोकाः द्वादशमासाः पञ्चर्तवः त्रय इमे लोकाः असावाधिक्य एकविगुंशः एष सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै भुवो देवानां कर्मणेत्युर्तु दीक्षा जुहोति ऋतूनेवास्मै कल्पयति अग्नये स्वाहा वायवे स्वाहेति जुहोत्यनन्तरित्यै अर्वाङ्यज्ञः सङ्क्रामत्वित्याप्तिर्जुहोति स्वर्गस्य लोकस्याप्त्यै भूतं भव्यं भविष्यदिति पर्याप्तिर्जुहोति स्वर्गस्य लोकस्य पर्याप्त्यै आमे गृहा भवन्तीत्याभूर्जुहोति स्वर्गस्य लोकस्याभूत्यै अग्निना तपोन्वभवदित्यनुभूर्जुहोति स्वर्गस्य लोकस्यानुभूत्यै स्वाहाधिमाधीताय स्वाहेति समस्तानि वैश्वदेवानि जुहोति समस्तमेव द्विषन्तं भ्रातृव्यमतिक्रामति तद्भ्यः स्वाहा
हनूभ्यागस्वाहेत्यङ्गहोमाञ्जुहोति अङ्गे अङ्गे वै पुरुषस्य पाप्मोपश्लिष्टः अङ्गादङ्गादेवैनं पाप्मनस्तेन मुञ्चति अञ्झेताय स्वाहा कृष्णाय स्वाहा श्वेताय स्वाहेत्यश्वरूपाणि जुहोति रूपैरेवैनगं समर्थयति ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहेत्योषधिहोमाञ्जुहोति हिमपाणी अलमेल मंगा दुःख प्रशमन अलमेल मंगा दुष्ट संहारिणी अलमेल मंगा शक्ति स्वरूप अलमेल मंगा दांत स्वरूपिणी अलमेल मंगा पाहि हरि प्रिय अलमेल मंगा पाहि मां पाहि अलमेल मंगा सौम्य संलक्षण अलमेल मंगा शांत स्वरूपिणी अलमेल मंगा संपत्करी पाहि अलमेल मंगा सर्वतीर्थस्थिता अलमेल मंगा पाहि हरि प्रिय अलमेल मंगा पाहि मां पाहि अलमेल मंगा आद्यंतरहित अलमेल मंगा आदिशक्तिवे नीवु अलमेल मंगा अतीत दुर्गा पाहि अलमेल मंगा अनंत नित्य पाहि अलमेल मंगा पाहि हरि प्रिय अलमेल मंगा पाहि मां पाहि अलमेल मंगा मंत्रमूर्ति पाहि अलमेल मंगा महोदरी देवी अलमेल मंगा श्री महापूज्य अलमेल मंगा श्री महाशक्ति अलमेल मंगा पाहि हरि प्रिय अलमेल मंगा पाहि मां पाहि अलमेल मंगा पद्मासनस्थिता अलमेल मंगा पद्ममाला धरा अलमेल मंगा पंचकोशात्मिका अलमेल मंगा पद्मसुंदरी पाहि अलमेल मंगा पाहि हरि प्रिय अलमेल मंगा पाहि मां पाहि अलमेल मंगा ॐ दद्भ्यः स्वाहा हनूभ्यागस्वाहेत्यङ्गहोमाञ्जुहोति अङ्गे अङ्गे वै पुरुषस्य पाप्मोपश्लिष्टः अङ्गादङ्गादेवैनं पाप्मनस्तेन मुञ्चति अञ्झ्येताय स्वाहा कृष्णाय स्वाहा अश्वेताय स्वाहेत्यश्वरूपाणि जुहोति रूपैरेवैनगं समर्थयति ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहेत्योषधिहोमाञ्जुहोति द्वयो वा ओषधयः पुष्पेभ्योऽन्याः फलं गृह्णन्ति मूलेभ्योऽन्याः ता एवोभयैरवरुन्धे वनस्पतिभ्यः स्वाहेति वनस्पतिहोमाञ्जुहोति आरण्यस्यान्नाद्यस्यावरुध्यै मेषस्त्वापचतैरवत्वित्यपाव्यानि जुहोति प्राणा वै देवा अपाव्याः प्राणानेवावरुन्धे कूप्या अभ्यः स्वाहाभ्यः स्वाहेत्यपागं होमा अञ्जुहोति अप्सु वा आपः अन्नं वा आपः
अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे अंभागुंसि जुहोति अयं वै लोको भागुंसि तस्य वसवोऽधिपतयः अग्निर्ज्योतिः यदंभागुंसि जुहोति इममेव लोकमवरुन्धे वसूनागुं सायुज्यं गच्छति अग्निञ्ज्योतिरवरुन्धे न भागुंसि जुहोति अन्तरिक्षं वै न भागुंसि तस्य रुद्रा अधिपतयः वायुर्ज्योतिः यन्न भागुंसि जुहोति अन्तरिक्षमेवावरुन्धे रुद्रानागुं सायुज्यं गच्छति वायुञ्ज्योतिरवरुन्धे महागुंसि जुहोति असौ वै लोको महागुंसि तस्यादित्या अधिपतयः सूर्यो ज्योतिः यन्महागुंसि जुहोति अमुमेव लोकमवरुन्धे आदित्यानागुं सायुज्यं गच्छति सूर्यं ज्योतिरवरुन्धे नमो राज्ञे नमो वरुणायेति यव्यानि जुहोति अन्नाद्यस्यावरुध्यै मयो भूर्वातो अभिवातोस्रा इति गव्यानि जुहोति पशूनामवरुध्यै प्राणाय स्वाहा व्यानाय स्वाहेति सन्तति होमाञ्जुहोति स्वर्गस्य लोकस्य सन्तत्यै सिताय स्वाहा सिताय स्वाहेति प्रमुक्तिर्जुहोति स्वर्गस्य लोकस्य प्रमुक्त्यै पृथिव्यै स्वाहान्तरिक्षाय स्वाहेत्याह यथा यजुरेवैतत् दत्वते स्वाहादन्तकाय स्वाहेति शरीरहोमाञ्जुहोति पितृलोकमेव तैर्यजमानो वरुन्धे कस्त्वायुनक्ति सत्त्वायुनक्त्विति परिधीनि युनक्ति इमे वै लोकाः परिधयः इमानेवास्मै लोकान् युनक्ति स्वर्गस्य लोकस्य समष्ट्यै यः प्राणतो य आत्मदा इति महिमानौ जुहोति स्वर्गो वै लोको महः स्वर्गमेव ताभ्यां लोकं यजमानो वरुन्धे आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामिति समस्तानि ब्रह्मवर्चसानि जुहोति ब्रह्मवर्चसमेव तैर्यजमानो वरुन्धे जज्ञिबीजमिति जुहोत्यनन्तरित्यै अग्नये समनमत्पृथिव्यै समनमदिति सन्नति होमाञ्जुहोति स्वर्गस्य लोकस्य सन्नत्यै भूताय स्वाहा भविष्यते स्वाहेति भूता भव्यौ होमौ जुहोति अयं वै लोको भूतम् असौ भविष्यत् अनयोरेव लोकयोः प्रतितिष्ठति सर्वस्याप्त्यै सर्वस्यावरुध्यै यदक्रन्दः प्रथमं जायमान इत्यश्वस्तोमीयं जुहोति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति यो अश्वमेधेन यजते य उचैनमेवं वेद यज्ञगं रक्षागस्य जिघागं सन् स एतान् प्रजापतिर्नक्तगं होमान् पश्यत् तान् जुहोत् तैर्वै स यज्ञात् रक्षागस्य पाहन् यन्नक्तगं होमान् जुहोति यज्ञादेवतैर्यजमानो रक्षागस्य पहन्ति उषसे स्वाहा व्युष्ट्यै स्वाहेत्यन्ततो जुहोति स्वर्गस्य लोकस्य समष्ट्यै एकयूपो वैकादशिनी वा अन्येषा यज्ञानां यूपा भवन्ति एकविगंशिन्यश्वमेधस्य स्वर्गस्य लोकस्याभिजित्यै बैलुवो वा खादिरो वा पालाशो वा अन्येषा यज्ञक्रतूनां यूपा भवन्ति राज्युदाल एकविंशत्यरत्निरश्वमेधस्य स्वर्गस्य लोकस्य समष्ट्यै नान्येषां पशूनान्ते जन्या अवद्यन्ति अवद्यन्त्यश्वस्य पाप्मा वै ते जनी पाप्मनोपहत्यै प्लक्षशाखायामन्येषां पशूनामवद्यन्ति वेतसशाखायामश्वस्य अप्सुयो निर्वा अश्वः अप्सुजो वेतसः स्व एवास्य यो नाववद्यति यूपेषु ग्राम्यान् पशून्नियुञ्जन्ति आरोकेष्वारण्यान् धारयन्ति पशूनां व्यावृत्यै आग्राम्यान् पशून् लभन्ते प्रारण्यान् सृजन्ति
पाप्मनोपहत्यै राज्जुदालमग्निष्ठं मिनोति भ्रूणहत्याया अपहत्यै पौतुद्रपाबभितो भवतः पुण्यस्य गन्धस्यावरुद्ध्यै भ्रूणहत्यामेवास्मादपहत्या पुण्येन गन्धेनोभयतः परिगृह्णाति षड्वैलुवा भवन्ति ब्रह्मवर्चसस्यावरुद्ध्यै षट्खादिराः तेजसोवरुद्ध्यै षट्पालाशाः सोमपीठस्यावरुद्ध्यै एकविंशतिः सम्पद्यन्ते एकविंशतिर्वै देवलोकाः 12 मासाः पञ्चर्तवः त्रय इमे लोकाः असावादित्य एकविंशः एष सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै 100 पशवो भवन्ति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति सर्वं वा अश्वमेध्याप्नोति अपरिमिता भवन्ति अपरिमितस्यावरुद्ध्यै ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् दक्षिणतो अन्येषां पशूनामवद्यन्ति उत्तरतोऽश्वस्येति वारुणो वा अश्वः एषा वै वरुणस्य दिक् स्वायामेवास्य दिश्यवद्यति यदितरेषां पशूनामवद्यति शतदेवत्यन्तेनावरुन्धे चिते एग्नावधिवैतसे कटेष्वञ्चिनोति अप्सुयो निर्वा अश्वः अप्सुजो वेतसः स्व एवैनञ्योनौ प्रतिष्ठापयति पुरस्तात् प्रत्यञ्छन्तु परञ्चिनोति पश्चात् प्राचीनङ्गो मृगम् प्राणापानावेवास्मिन् सम्यञ्चौ दधाति अश्वन्तु परङ्गो मृगमिति सद्बहुत एताञ्जुहोति येषान् लोकानामभिजित्यै आत्मनाभिजुहोति सात्मानमेवैनगं सतनुं करोति सात्मामुष्मिन् लोके भवति य एवं वेद अथो वसोरेव धारान्तेनावरुन्धे इलुवर्दाय स्वाहा बलिवर्दाय स्वाहेत्याह संवत्सरो वा इलुवर्दः परिवत्सरो बलिवर्दः संवत्सरादेव परिवत्सरादायुरवरुन्धे आयुरेवास्मिन् दधाति तस्मादश्वमेधयाजी जरसा विस्रसामुल्लोकमेति एकविंशो अग्निर्भवति एकविंशस्तोमः एकविंशतिर्यूपाः यथा वा अश्वावर्षभा वा वृषाणः सग्स्फुरेरन् एवमेतत्स्तोमाः सग्स्फुरन्ते यदेकविंशाः ते यत्समृच्छेरन् हन्येता आस्य यज्ञः 12 एवाग्निः स्यादित्याहुः 12 स्तोमः 11 यूपाः यद्वादशो अग्निर्भवति 12 मासाः संवत्सरः संवत्सरेणैवास्मा अन्नमवरुन्धे यद्दश यूपा भवन्ति 10 अक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे य 11 स्तन एवास्यैसः दुह एवैनान्तेन तदाहुः यद्वादशो अग्निः स्यात् 12 स्तोम 11 यूपाः यथा स्थूरिनायायात् तादृक्तत् एकविंश एवाग्निः स्यादित्याहुः एकविंशस्तोमः एकविंशतिर्यूपाः यथा प्रष्टिभिर्याति तादृगेव तत् यो वा अश्वमेधे तिस्रः ककुभो वेद ककुद्धराज्ञा अम्भवति एकविंशो अग्निर्भवति एकविंशस्तोमः एकविंशतिर्यूपाः एता वा अश्वमेधे तिस्रः ककुभः य एवं वेद ककुद्धराज्ञा अम्भवति यो वा अश्वमेधे 3 शीर्षाणि वेद शिरोहराज्ञा अम्भवति एकविंशो अग्निर्भवति एकविंशस्तोमः एकविंशतिर्यूपाः एतानि वा अश्वमेधे शीर्षाणि य एवं वेद शिरोहराज्ञा अम्भवति देवा वा अश्वमेधे पवमाने सुवर्गं लोकं न प्राजानन् तमश्वः प्राजानात्
यदश्वमेधेष्वेन मेध्येनोदञ्चो बहिष्पवमानगं सर्पन्ति सुवर्गस्य लोकस्य प्रज्ञात्यै न वै मनुष्यः सुवर्गं लोकमञ्जसा वेद अश्वो वै सुवर्गं लोकमञ्जसा वेद यदुद्गातोद्गायेत् यथा क्षेत्रज्ञोऽन्येन पथा प्रतिपादयेत् तादृक्तत् गातारमपरुध्य अश्वमुद्गीताय वृणीते यथा क्षेत्रज्ञोऽञ्जसा नयति एवमेवैनमश्वः सुवर्गं लोकमञ्जसा नयति पुच्छमन्वारभन्ते सुवर्गस्य लोकस्य समष्ट्यै हिङ्करोति सामैवाकः हिङ्करोति उद्गीत एवास्य सः वडवा उपरुन्धन्ति मिथुनत्वाय प्रजात्यै दगासीदश्वो मेध्य इत्याह प्राजापत्यो वा अश्वः प्रजापतिरुद्गीतः उद्गीतमेवावरुन्धे अथोर्क्सामयोरेव प्रतितिष्ठति हिरण्येनोपाकरोति ज्योतिर्वै हिरण्यं ज्योतिरेव मुखतो दधाति यजमाने च प्रजासु च अथो हिरण्यज्योतिरेव यजमानः सुवर्गं लोकमेति पुरुषो वै यज्ञः यज्ञः प्रजापतिः यदश्वे पशून्नियुञ्जन्ति यज्ञादेव तद्यज्ञं प्रयुङ्क्ते अश्वन्तु परङ्गोमृगं ताग्निष्ठ आलभते सेनामुखमेव तत्सद्युष्यति तस्माद्राजमुखं भीष्मं भावुकम् आग्नेयं कृष्णग्रीवं पुरस्ता अल्ललाटे पूर्वाग्निमेव तं कुरुते तस्मात् पूर्वाग्निं पुरस्तात् स्थापयन्ति पौष्णमन्वञ्चम् अन्नं वै पूषा तस्मात् पूर्वाग्नावाहार्यमाहरन्ति ऐन्द्रापौष्णमुपरिष्टात् ऐन्द्रो वै राजन्योन्नं पूषा अन्नाद्येनैवैनमुभयतः परिगृह्णाति तस्माद्राजन्यो अन्नादो भावुकः आग्नेयौ कृष्णग्रीवौ बाहुवोः बाहुवोरेव वीर्यं धत्ते तस्माद्राजन्यो बाहुबली भावुकः पाष्ट्रौ लोमशसख्यौ सख्योः सख्योरेव वीर्यं धत्ते तस्माद्राजन्य ऊरुबली भावुकः क्षितिपृष्ठौ बार्हस्पत्यौ पृष्ठे ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोपसीय आयत् सम्भूतं भूतं ग्रहकेतुः प्रभानाभान् सम्भान् ज्योतिष्मादित्ये रोशनो रोचमानः शोभनः शोभमानः कल्याणः
तस्माद्राजन्यो बाहुबली भावुकः त्वाष्ट्रो लोमशसक्थौ सख्योरेव वीर्यं धत्ते तस्माद्राजन्य ऊरुबली भावुकः शितिपृष्ठौ बार्हस्पत्यौ पृष्ठे ब्रह्मवर्चसमेवोपरिष्टात् धत्ते अथो कवचे एवैते अभितः पर्यूहते तस्माद्राजन्यः सन्नद्धो वीर्यं करोति धात्रे पृषोदरमधस्तात् प्रतिष्ठामेवैतां कुरुते अथो इयं वै दाता अस्यामेव प्रतितिष्ठति सौर्यं बलक्षं पुच्छे उत्सेधमेव तं कुरुते तस्मादुत्सेधं भये प्रजा अभिसग्श्रयन्ति प्रजापतिरश्वमेधमसृजत सोऽस्मात् सृष्टो आक्रामत् तमष्टादशिभिरनुप्रायुङ्क्ता तमाप्नोत् तमाप्त्वाष्टादशिभिरवारुन्ध यदष्टादशि न आलभ्यन्ते यज्ञमेव तैराप्त्वा यजमानो वरुन्धे संवत्सरस्य वा एषा प्रतिमा यदष्टादशिनः द्वादशमासाः पञ्चर्तवः संवत्सरोऽष्टादशः यदष्टादशि न आलभ्यन्ते संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे अग्निष्ठेऽन्यान् पशूनुपाकरोति इतरेषु यूपेष्वष्टादशिनो जामित्वाय नवनवालभ्यन्ते सवीर्यत्वाय यदारण्यैः सग्स्थापयेत् व्यवस्येतां पिता पुत्रौ यद्वानः क्रामेयुः विदूरङ्ग्रामयोर्ग्रामान्तौ स्याताम् ऋक्षिकाः पुरुषव्याघ्राः परिमोषिण आप्याधिनीस्तस्करा अरण्येष्वाजायेरन् तदाहुः अपशवो वा एते यदारण्यैः सग्स्थापयेत् क्षिप्रे यजमानमरण्यं मृतगं हरेयुः अरण्यायतना ह्यारण्याः पशव इति यत्पशून्नालभेत अनवरुद्ध अस्य पशवः स्युः यत्पर्यग्निकृतान् सृजेत् यज्ञवेषसङ्कुर्यात् यत्पशूनालभते तेनैव पशूनवरुन्धे यत्पर्यग्निकृतानुत्सृजत्ययज्ञवेषसाय अवरुद्धा अस्य पशवो भवन्ति न यज्ञवेषसम्भवति न यजमानमरण्यं मृतगं हरन्ति ग्राम्यैः सग्स्थापयति एते वै पशवः क्षेमो नाम सम्पिता पुत्रा ववस्यतः समध्वानः क्रामन्ति समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः नर्क्षिकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायन्ते सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्र सप्तधात्वा यजन्ति सप्तयोनीराप्रणस्वाघृतेन इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोप अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तद्विप्रासो विपन्यवो जागृवागं सस्समिन्धते विष्णोर्यत्परमं पदम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
जपा